अध षष्ठीदेवी स्तोत्रम्। नमो देव्यै महादेव्यै सिद्धेशान्त्यै नमो नमः। शुभायै देवसेनायै षष्ठीदेव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः। सृष्टै षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः। सारायै शारदायै च परादेव्यै नमो नमः। बालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदायै च कर्मणां प्रत्यक्षायै स्वभक्तानां षष्ठीदेव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधवर्जितायै षष्ठीदेव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी मानं देहि जयं देहि द्विषो जहि महेश्वरी धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः। देहि भूमिं प्रजां देहि विद्यां देहि सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्रः षष्ठीदेव्याः प्रसादतः। षष्ठीस्तोत्रमिदं ब्रह्मन् यः शृणोति तु वत्सरम् अपुत्रो लभते पुत्रं परं सुचिरजीविनं वर्षमेकं च यो भक्त्या सम्पूज्येदं शृणोति च सर्वपापाद्विनिर्मुक्तो महावन्द्या प्रसूयते वीरं पुत्रं च गुणिनं विद्यावन्तं यशस्विनं सुचिरायुष्यवन्तं च सूते देवी प्रसादतः। काकवन्द्या च या नारी मृतवत्सा च या भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति चेत् मासेन मुच्यते बालः षष्ठीदेवी प्रसादतः। इति श्रीदेवी भागवते महापुराणे नवमस्कन्धे षष्ठ्युपाख्याने षट्चत्वारिंशोऽध्यायः। श्रीमात्रे नमः।